श्री आदित्य स्तोत्रम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडानश्यति शृण्वतः आदित्यसविता सूर्यः पूषार्कः शीघ्रगोरविः भगस्त्वष्टार्यमाहंसो हेलिस्तेजो निधिर्हरिः दिननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमसङ्कासो भास्वानदितिनन्दनः ध्वान्तेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः सहस्ररश्मितरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः दुःखशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरं सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडानश्यति शृण्वतः आदित्यसविता सूर्यः पूषार्कः शीघ्रगोरविः भगस्त्वष्टार्यमाहंसो हेलिस्तेजो निधिर्हरिः दिननाथो दिनकरः
सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदाङ्गो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहिताङ्गस्तमोनुदः जगन्नाथोऽरविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमसङ्कासो भास्वानदितिनन्दनः ध्वान्तेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः सहस्ररश्मितरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः दुःखशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरं सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यसविता सूर्यः पूषार्कः शीघ्रगोरविः भगस्त्वष्टार्यमाहंसो हेलिस्तेजो निधिर्हरिः दिननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदाङ्गो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहिताङ्गस्तमोनुदः जगन्नाथोऽरविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमसङ्कासो भास्वानदितिनन्दनः
ध्वान्तेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चर्पिताजयः सहस्ररश्मितरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः दुःखशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यसविता सूर्यः पूषार्कः शीघ्रगोरविः भगस्त्वष्टार्यमाहंसो हेलिस्तेजो निधिर्हरिः दिननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमसङ्कासो भास्वानदितिनन्दनः ध्वान्तेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चर्पिताजयः सहस्ररश्मितरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः दुःखशोकापहर्ता च
कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरं सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजं नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यसविता सूर्यः पूषार्कः शीघ्रगो रविः भगस्त्वष्टार्यमाहंसो हेलिस्तेजो निधिर्हरिः दिननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमसङ्कासो भास्वानदितिनन्दनः ध्वान्तेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः सहस्ररश्मितरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः दुःखशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतैर्नामभिर्मर्त्यो
भक्त्या स्तौति दिवाकरं सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यसविता सूर्यः पूषार्कः शीघ्रगो रविः भगस्त्वष्टार्यमाहंसो हेलिस्तेजो निधिर्हरिः दिननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमसङ्कासो भास्वानदितिनन्दनः ध्वान्तेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः सहस्ररश्मितरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः दुःखशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरं सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहाराजन् जायते सततं नृणां
पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यसविता सूर्यः पूषार्कः शीघ्रगोरविः भगस्त्वष्टार्यमाहंसो हेलिस्तेजो निधिर्हरिः दिननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमसङ्कासो भास्वानदितिनन्दनः ध्वान्तेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः सहस्ररश्मितरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः दुःखशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरं सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजं नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यसविता सूर्यः पूषार्कः शीघ्रगोरविः भगस्त्वष्टार्यमाहंसो हेलिस्तेजो निधिर्हरिः दिननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः
पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहिताङ्गस्तमोनुदः जगन्नाथोऽरविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमसङ्कासो भास्वानदितिनन्दनः ध्वान्तेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः सहस्ररश्मितरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः दुःखशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरं सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजं नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यसविता सूर्यः पूषार्कः शीघ्रगोरविः भगस्त्वष्टार्यमाहंसो हेलिस्तेजो निधिर्हरिः दिननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहिताङ्गस्तमोनुदः जगन्नाथोऽरविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमसङ्कासो भास्वानदितिनन्दनः ध्वान्तेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी
शनैश्चर्पिताजयः सहस्ररश्मितरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः दुःखशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहाराजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यसविता सूर्यः पूषार्कः शीघ्रगोरविः भगस्त्वष्टार्यमाहंसो हेलिस्तेजो निधिर्हरिः दिननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमसङ्कासो भास्वानदितिनन्दनः ध्वान्तेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चर्पिताजयः सहस्ररश्मितरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः दुःखशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः
इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजन् जायते सततं नृणां पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यसविता सूर्यः पूषार्कः शीघ्रगो रविः भगस्त्वष्टार्यमाहंसो हेलिस्तेजो निधिर्हरिः दिननाथो दिनकरः सप्तसप्तिः प्रभाकरः विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरिदस्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताश्रयो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमसङ्कासो भास्वानदितिनन्दनः ध्वान्तेभसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः सहस्ररश्मितरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः दुःखशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विधुन्तुदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः
रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडाशान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम्।